अथ श्रीनारायण कवचम् राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वरम नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओंकारादीनि विन्यसेत् ओम नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादीयकरान्ताम अंगुल्यंगुष्ठपरवसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि शकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिशु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्ति मिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः
प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रम युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत् प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिंगे निष्पिंडि निष्पिंड्य जित प्रियासी कूष्मांडवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्ण पूरितो भीमस्वनो हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्र छादै दुषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्यां धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितो सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयं द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्त
तप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओंकारादीनि विन्यसेत्। ओम नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादीयकरान्ताम अंगुल्यंगुष्ठपरवसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद् गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे
निष्पिण्डि निष्पिण्ड्य जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टिं दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्रछादै दुषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितो सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयं द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वरमनारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो
मंत्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओंकारादीनि विन्यसेत् ओम नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादीयकरान्ताम अंगुल्यंगुष्ठपरवसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत् ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो तरमावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कम्पयन्
त्वमतिग्मधारा शिवरारिसैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमञ्छतचन्द्रछादै दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्यां धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोः सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयं द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहान्नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वरमनारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां ओङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा
करन्यासं ततः कुर्यात् द्वादशाक्षरविद्ययां प्रणवादीयकरान्ताम अङ्गुल्यङ्गुष्ठपरवसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो तरमावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्त शक्तिर मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कंपयन् त्वमतिग्मधारा शिवरारिसैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्रछादै दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च
सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः। सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्यां धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोः सूरयोथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयं द्विजः। योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा। ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः। सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान्। राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवस्तन्ममाख्याहि वरमनारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकरान्ताम अङ्गुल्यङ्गुष्ठपरवसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु
मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्ति मिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रम युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत् प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिंगे निष्पिंडि निष्पिंड्य जित प्रियासी कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्ण पूरितो भीमस्वनो हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्र छादै दुषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो
रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्यां धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्ष्यो दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितो सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वरमनारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओंकारादीनि विन्यसेत् ओम नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षर विद्ययां प्रणवादीयकरान्ताम अंगुल्यंगुष्ठपरवसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि शकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत्
ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्रछादै दुषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां
विकल्परहितः स्वयं भूषणायुधलिङ्गाख्यां धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितो सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयं द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वरमनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या ओङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्ययां प्रणवादीयकरान्ताम अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोव्यात्
त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनतकुमारोऽवतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवतान् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्ष्यं यथा वातसखो हुताशः गदे शनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कंपयन् त्वमतिग्मधारा शिवरारिसैन्यं मीषा प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षतचन्द्रछादै दुषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभ्यश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वाभ्यो हरेर्नामो रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः
प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितो सूरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वत्सात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचनादस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्।